अथ द्वितीयः पादः धान्यानां भवने क्षेत्रेखै व्रीहिशाल्योर्ढक यवयवकषष्टिकाद्यत् विभाषातिलमाशोमा भंगाणुभ्यः सर्वचर्मणः कृतः खखयौ यथा मुखसम्मुखस्य दर्शनः खः तत्सर्वादेः पथ्यङ्गकर्मपत्रपात्रम् व्याप्नोति आप्रपदम् प्राप्नोति अनुपदसर्वान्नायानयम् बद्धा भक्षयति नेयेषु परोवरपरम्परपुत्रपौत्रमनुभवति अवारपारात्यन्तानुकामम् गामी समाम समाम विजायते अद्यश्वीनावष्टब्धे आगवीनः अनुग्वलंगामी अध्वनो यत्खौ अभ्यमित्राच्छच गोष्ठात्खै भूतपूर्वे अश्वस्यैकाह गमः शालीनकोपीने अधृष्टा कार्ययोः व्रातेन जीवति साप्तपदीनं सख्यं हय्यंगवीनं संज्ञायां तस्य पाकमूले पील्वादिकर्णादिभ्यः कुणब्जाहचौ पक्षात्तिः तेन वित्तश्चुञ्चुप्चणपौ विनयिभ्याम् नानायो न सह वेश्यालच्छङ्कटचौ सम्प्रोदश्च कटच अवात्कुटारच्च न ते नासिकायाः संज्ञायाम् टीटैनाटज्भटचः नेर्बिडज्बिरीसचौ इनच्पिटच्चिकचिच उपाधिभ्याम् त्यकन्नासन्नारूढयोः कर्मणि घटोऽठच् तदस्य सञ्जातम् तारकादिभ्य इतच् प्रमाणे द्वयसज्दघ्नैमात्रचः पुरुषहस्तिभ्यामञ्च यत्तदेतेभ्यः परिमाणे वतुप किमिदम्भ्याम् वोघः किमस्सङ्ख्यापरिमाणे डति च सङ्ख्याया अवयवे तयप् द्वित्रिभ्याम् तयस्या यज्वा उभादुदात्तो नित्यम् तदस्मिन्नधिकमिति दशान्ताड्डः षदन्तविंशतेश्च सङ्ख्याया गुणस्य निमाने मयट् तस्य पूरणे डट् नान्तादसङ्ख्यादेर्मट् थट्च छन्दसि षट्कतिकतिपयचतुरान्थुक् बहुपूगगणसङ्घस्य तिथुक् वतोरिथुक् द्वेस्तीयः त्रेः सम्प्रसारणञ्च विंशत्यादिभ्यस्तमडन्यतरस्याम् नित्यं शतादिमासार्धमाससंवत्सराच्च षष्ट्यादेश्चासङ्ख्यादेः मतौ छः सूक्तसाम्नोः अध्यायानुवाकयोर्लुक् विमुक्तादिभ्योऽण् गोषदादिभ्योऽवुन् तत्र कुशलः पथः आकर्षादिभ्यः कन् धनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते उदराट्ठगाद्यूने
सस्येन परिजातः अंशं हारी तंत्रादचिरापहृते ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यां कारिणि अधिकं अनुकाभिकाभीकः कमिता पार्श्वेनान्विच्छति अयशूलदण्डाजिनाभ्यां ठक्ठयौ तावतिथं ग्रहणमिति लुग्वा स एषां ग्रामणीः शृङ्खलमस्य बन्धनं करभे उत्क उन्मनाः कालप्रयोजनाद्रोगे तदस्मिन्नन्नं प्राये संज्ञायां कुल्माशादै श्रोत्रियंश्छन्दोधीते श्राद्धमनेन भुक्तमिनिठनौ पूर्वादिनिः सपूर्वाच्च इष्टादिभ्यश्च छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरि अनुपद्यन्वेष्टा साक्षाद्द्रष्टरि संज्ञायां क्षेत्रियच् परक्षेत्रे चिकित्स्यः इन्द्रियमिन्द्रलिङ्गमिन्द्रदृष्टमिन्द्रसृष्टमिन्द्रजुष्टमिन्द्रदत्तमिति वा तदस्यास्त्यस्मिन्निति मतुप् रसादिभ्यश्च प्राणिस्थादातोलजन्यतरस्याम् सिद्ध्मादिभ्यश्च वत्सांसाभ्याम् कामबले फेनादिलच्च लोमादिपामादिपिच्छादिभ्यश्यनेलचः प्रज्ञाश्रद्धार्चाभ्योणः तपःसहस्राभ्यां विनीनी अञ्च सिकताशर्कराभ्याञ्च देशेलुबिलचौ च दन्त उन्नत उरच ऊषसुषिमुष्कमधोरः द्युद्रुभ्यां महा केशाद्वोन्यतरस्याम् गाण्ड्यजगात्संज्ञायाम् काण्डाण्डादीरन्नीरचौ रजः कृष्यासुतिपरिषदो वलच् दन्तशिखात्संज्ञायाम् ज्योत्स्नातमिस्राशृङ्गिणोर्जस्विन्नूर्जस्वलगोमिन्मलिनमलीमसाः अत इनिठनौ व्रीह्यादिभ्यश्च तुन्दादिभ्य इलच्च एकगोपूर्वाठै नित्यम् शतसहस्रान्ताच्च निष्कात् रूपादाहतप्रशंसयोर्यप् अस्माया मेधास्रजो विनिः बहुलं छन्दसि पूर्णायायुस् वाचोऽग्मिनिः आलजाटचौ बहुभाषिणि स्वामिन्नैश्वर्ये अर्ष आदिभ्योच द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः वातातीसाराभ्यां कुक्च वयसि पूरणात् सुखादिभ्यश्च धर्मशीलवर्णान्ताच्च हस्ताज्जातौ वर्णाद्ब्रह्मचारिणि पुष्करादिभ्यो देशे
बलादिभ्यो मतुबन्यतरस्याम् संज्ञायां मन्माभ्याम् कंशंभ्यां बभयुस्तितुतयसः तुन्दिबलिवटेर्भः अहं शुभमोर्युस् धान्यानां व्रातेन किम्मो विमुक्तादिभ्यः कालप्रयोजनात् प्रज्ञा श्रद्धा स्माया मेधा विंशतिः इति द्वितीयः पादः।